ओम हनु हनुमते नमः। आज आप दिव्य 11 मुखी हनुमान कवच श्रवण करने जा रहे हैं। एकादश हनुमान कवच श्रवण करने मात्र से हर तरह की बुरी बाधा, नकारात्मक ऊर्जा और दुष्ट शक्ति से मुक्ति मिलती है। प्रेत, भूत और तंत्र का नाश होता है। रोग, दोष और कष्ट का निवारण होता है। हनुमान जी की सुरक्षा और कृपा प्राप्त होती है। हर दिशा, हर कोण से आने वाली व्याधि, शत्रु, घात और संकट समाप्त हो जाते हैं। चलिए सुनते हैं दिव्य 11 मुखी हनुमान कवच। एकादशमुख हनुमत् कवचम लोपामुद्रोवाच कुंभोद्भवदया सिंधो श्रुतं हनुमतः प्रभो यंत्र मंत्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं कवचं श्रुत्वा प्रियायाः प्रस्त्रयान्वितं वक्तुं प्रचक्रमेऽत्र लोपामुद्रां प्रति प्रभुः अगस्तौवाच नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात् सनन्दनाय च महच्चतुरानन भाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ओमस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरयेत् स्फ्रें बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अंगुष्ठाभ्यां नमः रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः ॐ छं बीजरूपी करणौ मे शीताशोकविनाशनः इति मध्यमाभ्यां नमः ॐ बं बीजार्थश्च कंठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः ॐ ब्राह्म बीजं राक्षसेन्द्रस्य दर्पः पातु चोदरं शौं बीजमयो मध्यं मे पातु लङ्काभिदायकः ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः सुग्रीव सचिवः पातु जानुनी मे मनोजवः अपादमस्तकं पातु रामदूतो महाबलः ऊर्वे वानरवक्त्रो मां चाग्नेयां क्षत्रियान्तकृत दक्षिणे नारसिंहस्तु नैऋत्यं गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः एकादशमुखस्यैतदा दिव्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते फलश्रुतिः 40 सहस्राणि पठेत् श्रद्धात्मना नरः एकवारं पठेत् नित्यं कवचं सिद्धिदं महता द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात् प्रमादेकादशादेव मावर्तन कृतात् सुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते कामं तं
प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महता इत्येवमुक्त्वा कवचं महर्षिस्तूषणीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टिचित्तापि तदा तदीय पादौ ननामाति मुदा श्वभरतुः एकादशमुख हनुमत्कवचं सम्पूर्णम् ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः एकादशमुख हनुमत्कवचं लोपामुद्रोवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो यन्त्रे मन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं कवचं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमेऽत्र लोपामुद्रां प्रति प्रभुः अगस्तौवाच नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात् सनन्दनाय च महच्चतुरानन भाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ओमस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरयेत् स्फ्रें बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अंगुष्ठाभ्यां नमः रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः ॐ छं बीजरूपी करणौ मे शीताशोकविनाशनः इति मध्यमाभ्यां नमः ॐ बं बीजार्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः कवचम् ॐ बं बीजकीर्तितः पातु बाहू मे चाञ्जनीषुतः ॐ भ्रां बीजं राक्षसेन्द्रस्य दर्पः पातु चोदरं शौं बीजमयो मध्यं मे पातु लङ्काभिदायकः ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः सुग्रीव सचिवः पातु जानुनी मे मनोजवः अपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मां चाग्नेयां क्षत्रियान्तकृत दक्षिणे नारसिंहस्तु नैऋत्यं गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः एकादशमुखस्यैतदा दिव्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते फलश्रुतिः चत्वारिंशत् सहस्राणि पठेत् श्रद्धात्मना नरः एकवारं पठेत् नित्यं कवचं सिद्धिदं महता द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात् प्रमादेकादशादेव मावर्तन कृतात् सुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते कामं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महता इत्येवमुक्त्वा कवचं महर्षिस्तूषणीं बभूवेन्दुमुखीं
मुखीं नीक्ष संहृष्टिचित्तापि तदा तदीय पादौ ननामाति मुदा श्वभरतुः एकादशमुख हनुमत्कवचं सम्पूर्णम्। ॐ हनु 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 हनुमते नमः। ॐ हनु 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 हनुमते नमः। ॐ हनु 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 हनुमते नमः। एकादशमुख हनुमत्कवचं लोपामुद्रोवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो यन्त्रे मन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं कवचं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमेऽत्र लोपामुद्रां प्रति प्रभुः अगस्तौवाच नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात् सनन्दनाय च महच्चतुरानन भाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ओमस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरयेत् स्फ्रें बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अंगुष्ठाभ्यां नमः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः ॐ छं बीजरूपी करणौ मे शीताशोकविनाशनः इति मध्यमाभ्यां नमः ॐ बं बीजार्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः कवचम् ॐ बं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः ॐ भ्रां बीजं राक्षसेन्द्रस्य दर्पः पातु चोदरं शौं बीजमयो मध्यं मे पातु लङ्काभिदायकः ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः सुग्रीव सचिवः पातु जानुनी मे मनोजवः अपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मां चाग्नेयां क्षत्रियान्तकृत दक्षिणे नारसिंहस्तु नैऋत्यं गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः एकादशमुखस्यैतदा दिव्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते फलश्रुतिः चत्वारिंशत्सहस्राणि पठेत् श्रद्धात्मना नरः एकवारं पठेत् नित्यं कवचं सिद्धिदं महता द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात् प्रमादेकादशादेव मावर्तन कृतात् सुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते कामं तं
प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत इत्येवमुक्त्वा कवचं महर्षिस्तूषणीं बभूवेन्दुमुखीं निरीक्ष संहृष्टिचित्तापि तदा तदीय पादौ ननामाति मुदा श्वभरतुः एकादशमुख हनुमत्कवचं सम्पूर्णम् ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः एकादशमुख हनुमत्कवचं लोपामुद्रोवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो यन्त्र मन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं कवचं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमेऽत्र लोपामुद्रां प्रति प्रभुः अगस्तौवाच नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरात् सनन्दनाय च महच्चतुरानन भाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ओमस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरयेत् स्फ्रें बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अंगुष्ठाभ्यां नमः रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः ॐ छं बीजरूपी करणौ मे शीताशोकविनाशनः इति मध्यमाभ्यां नमः ॐ बं बीजार्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः ॐ ब्रां बीजं राक्षसेन्द्रस्य दर्पः पातु चोदरं शौं बीजमयो मध्यं मे पातु लङ्काभिदायकः ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः सुग्रीव सचिवः पातु जानुनी मे मनोजवः अपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मां चाग्नेयां क्षत्रियान्तकृत दक्षिणे नारसिंहस्तु नैऋत्यं गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः एकादशमुखस्यैतदा दिव्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते फलश्रुतिः चत्वारिंशत्सहस्राणि पठेत् श्रद्धात्मना नरः एकवारं पठेत् नित्यं कवचं सिद्धिदं महता द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात् रमादेकादशादेव महाभारतं कृतात् सुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते कामं तं
प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत इत्येवमुक्त्वा कवचं महर्षिस्तूषणीं बभूवेन्दुमुखीं निरीक्ष संहृष्टिचित्तापि तदा तदीय पादौ ननामाति मुदा श्वभरतुः एकादशमुख हनुमत्कवचं सम्पूर्णम् ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः एकादशमुख हनुमत्कवचं लोपामुद्रोवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो यन्त्र मन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं कवचं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमेऽत्र लोपामुद्रां प्रति प्रभुः अगस्तौवाच नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात् सनन्दनाय च महच्चतुरानन भाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ओमस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरयेत् स्फ्रें बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अंगुष्ठाभ्यां नमः रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः ॐ छं बीजरूपी करणौ मे शीताशोकविनाशनः इति मध्यमाभ्यां नमः ॐ वं बीजार्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः कवचम् ॐ वं बीजकीर्तितः पातु बाहू मे चाञ्जनीषुतः ॐ भ्रां बीजं राक्षसेन्द्रस्य दर्पः पातु चोदरं शौं बीजमयो मध्यं मे पातु लङ्काभिदायकः ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः सुग्रीव सचिवः पातु जानुनी मे मनोजवः अपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मां चाग्नेयां क्षत्रियान्तकृत दक्षिणे नारसिंहस्तु नैऋत्यं गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः एकादशमुखस्यैतदा दिव्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते फलश्रुतिः चत्वारिंशत् सहस्राणि पठेत् श्रद्धात्मना नरः एकवारं पठेत् नित्यं कवचं सिद्धिदं महता द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात् प्रमादेकादशादेव मावर्तन कृतात् सुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते कामं तं
प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत इत्येवमुक्त्वा कवचं महर्षिस्तूषणीं बभूवेन्दुमुखीं निरीक्ष संहृष्टिचित्तापि तदा तदीय पादौ ननामाति मुदा श्वभरतुः एकादशमुख हनुमत्कवचं सम्पूर्णम् ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः एकादशमुख हनुमत्कवचं लोपामुद्रोवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो यन्त्र मन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं कवचं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमेऽत्र लोपामुद्रां प्रति प्रभुः अगस्तौवाच नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात् सनन्दनाय च महच्चतुरानन भाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ओमस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरयेत् स्फ्रें बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अंगुष्ठाभ्यां नमः रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः ॐ छं बीजरूपी करणौ मे शीताशोकविनाशनः इति मध्यमाभ्यां नमः ॐ बं बीजार्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः ॐ भ्रां बीजं राक्षसेन्द्रस्य दर्पः पातु चोदरं शौं बीजमयो मध्यं मे पातु लङ्काभिदायकः ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः सुग्रीव सचिवः पातु जानुनी मे मनोजवः अपादमस्तकं पातु रामदूतो महाबलः ऊर्वे वानरवक्त्रो मां चाग्नेयां क्षत्रियान्तकृत दक्षिणे नारसिंहस्तु नैऋत्यं गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः एकादशमुखस्यैतदा दिव्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते फलश्रुतिः चत्वारिंशत्सहस्राणि पठेत् श्रद्धात्मना नरः एकवारं पठेत् नित्यं कवचं सिद्धिदं महता द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात् प्रमादेकादशादेव मावर्तन कृतात् सुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते
कामं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत इत्येवमुक्त्वा कवचं महर्षिस्तूषणीं बभूवेन्दुमुखीं निरीक्ष संहृष्टिचित्तापि तदा तदीय पादौ ननामाति मुदा श्वभरतुः एकादशमुख हनुमत्कवचं सम्पूर्णम् ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः एकादशमुख हनुमत्कवचं लोपामुद्रोवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो यन्त्र मन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं कवचं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमेऽत्र लोपामुद्रां प्रति प्रभुः अगस्तौवाच नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात् सनन्दनाय च महच्चतुरानन भाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ओमस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरयेत् स्फ्रें बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अंगुष्ठाभ्यां नमः रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः ॐ छं बीजरूपी करणौ मे शीताशोकविनाशनः इति मध्यमाभ्यां नमः ॐ बं बीजार्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः ॐ ब्रां बीजं राक्षसेन्द्रस्य दर्पः पातु चोदरं शौं बीजमयो मध्यं मे पातु लङ्काभिदायकः ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः सुग्रीव सचिवः पातु जानुनी मे मनोजवः अपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मां चाग्नेयां क्षत्रियान्तकृत दक्षिणे नारसिंहस्तु नैऋत्यं गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः एकादशमुखस्यैतदा दिव्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते फलश्रुतिः चत्वारिंशत्सहस्राणि पठेत् श्रद्धात्मना नरः एकवारं पठेत् नित्यं कवचं सिद्धिदं महता द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात् प्रमादेकादशादेव मावरतन कृतात् सुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते कामं तं
प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत इत्येवमुक्त्वा कवचं महर्षिस्तूषणीं बभूवेन्दुमुखीं निरीक्ष संहृष्टिचित्तापि तदा तदीय पादौ ननामाति मुदा स्वभरतुः एकादशमुख हनुमत्कवचं सम्पूर्णम् ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः।